इन्द्रो विश्वस्य राजति उमासहस्रम् द्वितीयं शतकम् पञ्चमः स्तवकः उपजातिवृत्तम् परिणयः श्रीखण्डचर्चामिवकल्पयन्त्यो मुहुः कपोलेषु सखीजनस्य श्रीकण्ठकान्ताः सिताङ्कुराणां श्रीमन्ति कुर्वन्तु जगन्ति भासः कीर्तिर्वलक्षा कुसुमायुधस्य स्वर्णाद्रिकोदण्डजयोन्नतस्य दरस्मितश्रीर्द्विरदास्य मातुर्द्राघीयसीं वो वितनोतु भूतिम् प्रमध्यमानामृतराशिवीचिप्रोद्गच्छदच्छाच्छतुषारकल्पाः युष्माकमिच्छां विदधत्वमोघां विघ्नेशमातुर्दरहासलेशाः चन्द्रातपः कश्चन सम्प्रसन्नो महेशनेत्रातिथितर्पणो नः मनोभिलाषं सफलीकरोतु महेश्वरीहासलवप्रकाशः वलक्षवक्षोजपटाञ्चलेनाचलेन सार्धं कृतकेलयो नः पुरत्रयारातिकळत्रहास भासो निरासं विपदां क्रियासुः भूयासुरायासकराणि तानि स्मितानि भूतेश मृगीदृशो नः येषां त्विषो बिभ्रति दिग्वधूटी गण्डेषु कर्पूरपरागलीलाम् कुर्वन्तु कामं सफलं मदीयं कुलाद्रिकन्या हसितानि तानि येषां मयूखैः क्रियते सिताद्रेरुद्यानवाटीषु नवो वसन्तः आम्रेडितं भूषणचन्द्रभासां नासाविभूषा महसां द्विरुक्तिः पुरारिनारी स्मितकान्तयो मे पूर्णानि कुर्वन्तु समीहितानि निर्माय विश्वालयमम्ब सर्वस्त्वया समं शिल्पविदासशिल्पी विहर्तुमिच्छन्न इवोढुमैच्छन्नारीं भवन्तीं पुरुषो भवंस्त्वाम् दिव्यं दुकूलं धवलं दधाना वेण्या फणीन्द्रोपमया लसन्ती प्रफुल्लराजीवविलोचना त्वं प्रपञ्चभर्तुर्नयनान्यहर्षीः प्रत्यङ्गबन्धं ज्वलदुत्तमं ते भुजङ्गराजोपमवेणिरूपम् आत्मैकनिष्ठस्य च विश्वभर्तुराराधयामास विलोचनानि अभूस्त्वमाद्यस्य मनोमदायास चापि ते प्रीतिपदं बभूव न केवलं वां सकलस्य चासीद्दाम्पत्यबन्धस्य तदम्बबीजम् तवातिकान्ता नयनान्तवृत्तिर्हासः पुरारेश्च नवेन्दुहारी उभौ विवाहोत्सवपूर्वरङ्गं निर्वर्तयामास तुरादिरामे
दातुं प्रभुः सान्त्वयितुं समर्थः कर्तुं क्षमस्तर्जयितुं च शक्तः संरक्षतान् मां तव सर्ववन्द्ये करस्तुषारां सुभृता गृहीतः स्प्रष्टुं न शक्त्या परमे परैस्त्वं स चान्यया चिन्तयितुं न शक्यः त्वमेव सर्वस्य स एव तेऽम्ब दाम्पत्यमेवं युवयोस्तु सत्यम् निजाद्वतं सेन्दुत इन्दुमन्यमुत्पाद्यते शम्भुरदाद्वतं सम् मूर्तामिवासौ सुभगात्रिरात्रिं प्राप्य त्वदीयां कबरीं चकासे बभूविधागेन्द्रगृहे यदा त्वं सचेश्वरस्तत्र चकारवासम् विलोकमानस्तव देवि विद्युत्पाञ्चालिकायाः कमनीयभावम् सिद्धं सवां साधयितुं प्रवृत्तो योगं प्रदग्धो मदनश्च कल्पे वसीति कीर्तिं गिरिशस्य भर्तुं तुभ्यं त्वपर्णेति यशश्च कर्तुम् घोरं तपश्चेद्रचितं त्वयापि प्राग्रूपभर्तुः समनुग्रहाय विहाय यत्नं क इहाखिलाम्बसम्बद्धमप्यर्थमुपैतु जन्तुः ज्वलत्कपर्धो दहनाङ्कभालः कपालमालीकरिकृत्तिवासाः भुजङ्गभूषोभसिताङ्गरागः पुष्पेषु वैरीपरुषाट्टहासः श्मशानवासी पुरुषस्त्रिशूली जहारते चेदनघाङ्गिचेतः दृष्टान्तमर्धोऽयमवापनैव प्रीतिर्बहिः कारणमाश्रितेति रूपं पुरारेरथवा तदेतत्सेयं च चेष्टा समयान्तरेषु कान्तं वपुः कान्ततराश्च लीलास्त्वया समं खेलितुमेष धत्ते प्रहृष्टयक्षः समवेतसिद्धो नृत्यद्गणेन्द्रो विकसन्मुनीन्द्रः भूयोऽपि योगो युवयोर्गिमाद्रौ बभारमातर्मगमद्वितीयम् महेश्वरस्त्वां परिणीय लेभे यावात्मजौ द्वावनघाङ्गिमुख्यौ एकस्तयोर्भ्राम्यति विश्वमत्तुं भ्रूभृत्तटीराश्रयते बतान्यः संकीर्तयन्त्यो जगतां जनन्याः कल्याणवार्ताः कमनीयकीर्ते इमाः प्रमोदाय सतां भवन्तु सन्दर्भशुद्धा उपजातयोनः इति पंचमः स्तवकः। इन्द्रो विश्वस्य राजते